विश्वनाथाय नमः। ॐ काशीनाथाय नमः। ॐ भूतपदये नमः। ॐ भूतभावनाय नमः। ॐ दिगम्बराय नमः। ॐ कृत्तिवाससे नमः। ॐ पिनाकिने नमः। ॐ शूलपाणये नमः। ॐ खड्वाङ्गिने नमः। ॐ कपालिने नमः। ॐ आशुतोषाय नमः। ॐ भोलेनाथाय नमः। ॐ मृत्युञ्जयाय नमः। ॐ कालकालाय नमः। ॐ महाकालाय नमः। ॐ कालेश्वराय नमः। ॐ त्रिपुरान्तकाय नमः। ॐ कामारये नमः। ॐ अन्धकासुरसूदनाय नमः। ॐ दक्षाध्वरहराय नमः। ॐ वीरभद्रनाथाय नमः। ॐ नटराजाय नमः। ॐ नित्यप्रियाय नमः। ॐ योगेश्वराय नमः। ॐ योगीश्वराय नमः। ॐ योगाधिपाय नमः। ॐ आदियोगिने नमः। ॐ ध्यानगम्याय नमः। ॐ तपस्विने नमः। ॐ अव्ययाय नमः। ॐ अनन्ताय नमः। ॐ अजाय नमः। ॐ सनातनाय नमः। ॐ परमात्मने नमः। ॐ परब्रह्मणे नमः। ॐ विश्वेश्वराय नमः। ॐ जगदीश्वराय नमः। ॐ सर्वेश्वराय नमः। ॐ देवदेवाय नमः। ॐ देवाधिदेवाय नमः। ॐ ईश्वराय नमः। ॐ सर्वज्ञाय नमः। ॐ सर्वात्मने नमः। ॐ विश्वरूपाय नमः। ॐ विश्वम्भराय नमः। ॐ स्थाणवे नमः। ॐ सर्वाय नमः। ॐ उग्राय नमः। ॐ भीमाय नमः। ॐ भवाय नमः। ॐ भवेशाय नमः। ॐ भवनाथाय नमः। ॐ सदाशिवाय नमः। ॐ शाश्वताय नमः। ॐ अनादये नमः। ॐ अविनाशिने नमः। ॐ निर्गुणाय नमः। ॐ सगुणाय नमः। ॐ ओङ्कारस्वरूपाय नमः। ॐ प्राणवस्वरूपाय नमः। ॐ वेदस्वरूपाय नमः। ॐ वेदान्तसाराय नमः। ॐ ज्ञानमूर्तये नमः। ॐ ज्ञानगम्याय नमः। ॐ करुणासागराय नमः। ॐ दयामूर्तये नमः। ॐ भक्तवत्सलाय नमः। ॐ वरदाय नमः। ॐ अभयप्रदाय नमः। ॐ मङ्गलमूर्तये नमः। ॐ शान्तस्वरूपाय नमः। ॐ आनन्दमयाय नमः। ॐ परमेश्वराय नमः। ॐ लिङ्गरूपाय नमः। ॐ ज्योतिर्लिङ्गस्वरूपाय नमः। ॐ सोमेश्वराय नमः। ॐ नागभूषणाय नमः। ॐ वृषवाहनाय नमः। ॐ भस्माङ्गरागाय नमः। ॐ व्योमकेशाय नमः। ॐ दिगवाससे नमः। ॐ कृपानिधये नमः। ॐ जगत्पित्रे नमः। ॐ लोकनाथाय नमः। ॐ भुवनेश्वराय नमः। ॐ शिवशम्भवे नमः। ॐ सदाशिवाय नमः। ॐ विश्वनाथाय नमः। ॐ काशीनाथाय नमः। ॐ भूतपदये नमः। ॐ भूतभावनाय नमः। ॐ दिगम्बराय नमः। ॐ कृत्तिवाससे नमः। ॐ पिनाकिने नमः। ॐ शूलपाणये नमः। ॐ खड्वाङ्गिने नमः। ॐ कपालिने नमः। ॐ आशुतोषाय नमः। ॐ भोलेनाथाय नमः। ॐ मृत्युञ्जयाय नमः। ॐ कालकालाय नमः। ॐ महाकालाय नमः। ॐ कालेश्वराय नमः। ॐ त्रिपुरान्तकाय नमः। ॐ कामारये नमः। ॐ अन्धकासुरसूदनाय नमः। ॐ दक्षाध्वरहराय नमः। ॐ वीरभद्रनाथाय नमः। ॐ नटराजाय नमः। ॐ नित्यप्रियाय नमः। ॐ योगेश्वराय नमः। ॐ योगीश्वराय नमः। ॐ योगाधिपाय नमः। ॐ आदियोगिने नमः। ॐ ध्यानगम्याय नमः। ॐ तपस्विने नमः। ॐ अव्ययाय नमः। ॐ अनन्ताय नमः। ॐ अजाय नमः। ॐ सनातनाय नमः। ॐ परमात्मने नमः। ॐ परब्रह्मणे नमः। ॐ विश्वेश्वराय नमः। ॐ जगदीश्वराय नमः। ॐ सर्वेश्वराय नमः। ॐ देवदेवाय नमः। ॐ देवादिदेवाय नमः। ॐ ईश्वराय नमः। ॐ सर्वज्ञाय नमः। ॐ सर्वात्मने नमः। ॐ विश्वरूपाय नमः। ॐ विश्वम्भराय नमः। ॐ स्थाणवे नमः। ॐ सर्वाय नमः। ॐ उग्राय नमः। ॐ भीमाय नमः। ॐ भवाय नमः। ॐ भवेशाय नमः। ॐ भवनाथाय नमः। ॐ सदाशिवाय नमः। ॐ शाश्वताय नमः। ॐ अनादये नमः। ॐ अविनाशिने नमः। ॐ निर्गुणाय नमः। ॐ सगुणाय नमः। ॐ ओङ्कारस्वरूपाय नमः। ॐ प्राणवस्वरूपाय नमः। ॐ वेदस्वरूपाय नमः। ॐ वेदान्तसाराय नमः। ॐ ज्ञानमूर्तये नमः। ॐ ज्ञानगम्याय नमः। ॐ करुणासागराय नमः। ॐ दयामूर्तये नमः। ॐ भक्तवत्सलाय नमः। ॐ वरदाय नमः। ॐ अभयप्रदाय नमः। ॐ मङ्गलमूर्तये नमः। ॐ शान्तस्वरूपाय नमः। ॐ आनन्दमयाय नमः। ॐ परमेश्वराय नमः। ॐ लिङ्गरूपाय नमः। ॐ ज्योतिर्लिङ्गस्वरूपाय नमः। ॐ सोमेश्वराय नमः। ॐ नागभूषणाय नमः। ॐ वृषवाहनाय नमः। ॐ भस्माङ्गरागाय नमः। ॐ व्योमकेशाय नमः। ॐ दिगवाससे नमः। ॐ कृपानिधये नमः। ॐ जगत्पित्रे नमः। ॐ लोकनाथाय नमः। ॐ भुवनेश्वराय नमः। ॐ शिवशम्भवे नमः। ॐ सदाशिवाय नमः। ॐ विश्वनाथाय नमः। ॐ काशीनाथाय नमः। ॐ भूतपदये नमः। ॐ भूतभावनाय नमः। ॐ दिगम्बराय नमः। ॐ कृत्तिवाससे नमः। ॐ पिनाकिने नमः। ॐ शूलपाणये नमः। ॐ खड्वाङ्गिने नमः। ॐ कपालिने नमः। ॐ आशुतोषाय नमः। ॐ भोलेनाथाय नमः। ॐ मृत्युञ्जयाय नमः। ॐ कालकालाय नमः। ॐ महाकालाय नमः। ॐ कालेश्वराय नमः। ॐ त्रिपुरान्तकाय नमः। ॐ कामारये नमः। ॐ अन्धकासुरसूदनाय नमः। ॐ दक्षाध्वरहराय नमः। ॐ वीरभद्रनाथाय नमः। ॐ नटराजाय नमः। ॐ नित्यप्रियाय नमः। ॐ योगेश्वराय नमः। ॐ योगीश्वराय नमः। ॐ योगाधिपाय नमः। ॐ आदियोगिने नमः। ॐ ध्यानगम्याय नमः। ॐ तपस्विने नमः। ॐ अव्ययाय नमः। ॐ अनन्ताय नमः। ॐ अजाय नमः। ॐ सनातनाय नमः। ॐ परमात्मने नमः। ॐ परब्रह्मणे नमः। ॐ विश्वेश्वराय नमः। ॐ जगदीश्वराय नमः। ॐ सर्वेश्वराय नमः। ॐ देवदेवाय नमः। ॐ देवाधिदेवाय नमः। ॐ ईश्वराय नमः। ॐ सर्वज्ञाय नमः। ॐ सर्वात्मने नमः। ॐ विश्वरूपाय नमः। ॐ विश्वम्भराय नमः। ॐ स्थाणवे नमः। ॐ सर्वाय नमः। ॐ उग्राय नमः। ॐ भीमाय नमः। ॐ भवाय नमः। ॐ भवेशाय नमः। ॐ भवनाथाय नमः। ॐ सदाशिवाय नमः। ॐ शाश्वताय नमः। ॐ अनादये नमः। ॐ अविनाशिने नमः। ॐ निर्गुणाय नमः। ॐ सगुणाय नमः। ॐ ओङ्कारस्वरूपाय नमः। ॐ प्राणवस्वरूपाय नमः। ॐ वेदस्वरूपाय नमः। ॐ वेदान्तसाराय नमः। ॐ ज्ञानमूर्तये नमः। ॐ ज्ञानगम्याय नमः। ॐ करुणासागराय नमः। ॐ दयामूर्तये नमः। ॐ भक्तवत्सलाय नमः। ॐ वरदाय नमः। ॐ अभयप्रदाय नमः। ॐ मङ्गलमूर्तये नमः। ॐ शान्तस्वरूपाय नमः। ॐ आनन्दमयाय नमः। ॐ परमेश्वराय नमः। ॐ लिङ्गरूपाय नमः। ॐ ज्योतिर्लिङ्गस्वरूपाय नमः। ॐ सोमेश्वराय नमः। ॐ नागभूषणाय नमः। ॐ वृषवाहनाय नमः। ॐ भस्माङ्गरागाय नमः। ॐ व्योमकेशाय नमः। ॐ दिगवाससे नमः। ॐ कृपानिधये नमः। ॐ जगत्पित्रे नमः। ॐ लोकनाथाय नमः। ॐ भुवनेश्वराय नमः। ॐ शिवशम्भवे नमः। ॐ सदाशिवाय नमः। ॐ विश्वनाथाय नमः। ॐ काशीनाथाय नमः। ॐ भूतपदये नमः। ॐ भूतभावनाय नमः। ॐ दिगम्बराय नमः। ॐ कृत्तिवाससे नमः। ॐ पिनाकिने नमः। ॐ शूलपाणये नमः। ॐ खड्वाङ्गिने नमः। ॐ कपालिने नमः। ॐ आशुतोषाय नमः। ॐ भोलेनाथाय नमः। ॐ मृत्युञ्जयाय नमः। ॐ कालकालाय नमः। ॐ महाकालाय नमः। ॐ कालेश्वराय नमः। ॐ त्रिपुरान्तकाय नमः। ॐ कामारये नमः। ॐ अन्धकासुरसूदनाय नमः। ॐ दक्षाध्वरहराय नमः। ॐ वीरभद्रनाथाय नमः। ॐ नटराजाय नमः। ॐ नित्यप्रियाय नमः। ॐ योगेश्वराय नमः। ॐ योगीश्वराय नमः। ॐ योगाधिपाय नमः। ॐ आदियोगिने नमः। ॐ ध्यानगम्याय नमः। ॐ तपस्विने नमः। ॐ अव्ययाय नमः। ॐ अनन्ताय नमः। ॐ अजाय नमः। ॐ सनातनाय नमः। ॐ परमात्मने नमः। ॐ परब्रह्मणे नमः। ॐ विश्वेश्वराय नमः। ॐ जगदीश्वराय नमः। ॐ सर्वेश्वराय नमः। ॐ देवदेवाय नमः। ॐ देवाधिदेवाय नमः। ॐ ईश्वराय नमः। ॐ सर्वज्ञाय नमः। ॐ सर्वात्मने नमः। ॐ विश्वरूपाय नमः। ॐ विश्वम्भराय नमः। ॐ स्थाणवे नमः। ॐ सर्वाय नमः। ॐ उग्राय नमः। ॐ भीमाय नमः। ॐ भवाय नमः। ॐ भवेशाय नमः। ॐ भवनाथाय नमः। ॐ सदाशिवाय नमः। ॐ शाश्वताय नमः। ॐ अनादये नमः। ॐ अविनाशिने नमः। ॐ निर्गुणाय नमः। ॐ सगुणाय नमः। ॐ ओङ्कारस्वरूपाय नमः। ॐ प्राणवस्वरूपाय नमः। ॐ वेदस्वरूपाय नमः। ॐ वेदान्तसाराय नमः। ॐ ज्ञानमूर्तये नमः। ॐ ज्ञानगम्याय नमः। ॐ करुणासागराय नमः। ॐ दयामूर्तये नमः। ॐ भक्तवत्सलाय नमः। ॐ वरदाय नमः। ॐ अभयप्रदाय नमः। ॐ मङ्गलमूर्तये नमः। ॐ शान्तस्वरूपाय नमः। ॐ आनन्दमयाय नमः। ॐ परमेश्वराय नमः। ॐ लिङ्गरूपाय नमः। ॐ ज्योतिर्लिङ्गस्वरूपाय नमः। ॐ सोमेश्वराय नमः। ॐ नागभूषणाय नमः। ॐ वृषवाहनाय नमः। ॐ भस्माङ्गरागाय नमः। ॐ व्योमकेशाय नमः। ॐ दिग्वाससे नमः। ॐ कृपानिधये नमः। ॐ जगत्पित्रे नमः। ॐ लोकनाथाय नमः। ॐ भुवनेश्वराय नमः। ॐ शिवशम्भवे नमः। ॐ सदाशिवाय नमः। ॐ विश्वनाथाय नमः। ॐ काशीनाथाय नमः। ॐ भूतपदये नमः। ॐ भूतभावनाय नमः। ॐ दिगम्बराय नमः। ॐ कृत्तिवाससे नमः। ॐ पिनाकिने नमः। ॐ शूलपाणये नमः। ॐ खड्वाङ्गिने नमः। ॐ कपालिने नमः। ॐ आशुतोषाय नमः। ॐ भोलेनाथाय नमः। ॐ मृत्युञ्जयाय नमः। ॐ कालकालाय नमः। ॐ महाकालाय नमः। ॐ कालेश्वराय नमः। ॐ त्रिपुरान्तकाय नमः। ॐ कामारये नमः। ॐ अन्धकासुरसूदनाय नमः। ॐ दक्षाध्वरहराय नमः। ॐ वीरभद्रनाथाय नमः। ॐ नटराजाय नमः। ॐ नित्यप्रियाय नमः। ॐ योगेश्वराय नमः। ॐ योगीश्वराय नमः। ॐ योगाधिपाय नमः। ॐ आदियोगिने नमः। ॐ ध्यानगम्याय नमः। ॐ तपस्विने नमः। ॐ अव्ययाय नमः। ॐ अनन्ताय नमः। ॐ अजाय नमः। ॐ सनातनाय नमः। ॐ परमात्मने नमः। ॐ परब्रह्मणे नमः। ॐ विश्वेश्वराय नमः। ॐ जगदीश्वराय नमः। ॐ सर्वेश्वराय नमः। ॐ देवदेवाय नमः। ॐ देवाधिदेवाय नमः। ॐ ईश्वराय नमः। ॐ सर्वज्ञाय नमः। ॐ सर्वात्मने नमः। ॐ विश्वरूपाय नमः। ॐ विश्वम्भराय नमः। ॐ स्थाणवे नमः। ॐ सर्वाय नमः। ॐ उग्राय नमः। ॐ भीमाय नमः। ॐ भवाय नमः। ॐ भवेशाय नमः। ॐ भवनाथाय नमः। ॐ सदाशिवाय नमः। ॐ शाश्वताय नमः। ॐ अनादये नमः। ॐ अविनाशिने नमः। ॐ निर्गुणाय नमः। ॐ सगुणाय नमः। ॐ ओङ्कारस्वरूपाय नमः। ॐ प्राणवस्वरूपाय नमः। ॐ वेदस्वरूपाय नमः। ॐ वेदान्तसाराय नमः। ॐ ज्ञानमूर्तये नमः। ॐ ज्ञानगम्याय नमः। ॐ करुणासागराय नमः। ॐ दयामूर्तये नमः। ॐ भक्तवत्सलाय नमः। ॐ वरदाय नमः। ॐ अभयप्रदाय नमः। ॐ मङ्गलमूर्तये नमः। ॐ शान्तस्वरूपाय नमः। ॐ आनन्दमयाय नमः। ॐ परमेश्वराय नमः। ॐ लिङ्गरूपाय नमः। ॐ ज्योतिर्लिङ्गस्वरूपाय नमः। ॐ सोमेश्वराय नमः। ॐ नागभूषणाय नमः। ॐ वृषवाहनाय नमः। ॐ भस्माङ्गरागाय नमः। ॐ व्योमकेशाय नमः। ॐ दिग्वाससे नमः। ॐ कृपानिधये नमः। ॐ जगत्पित्रे नमः। ॐ लोकनाथाय नमः। ॐ भुवनेश्वराय नमः। ॐ शिवशम्भवे नमः। ॐ सदाशिवाय नमः।